शैलम् सदाहम् शरणम् प्रपद्ये हिरण्महीमेरुसमांसारा कौमोदकीम् दैत्यगुवैकपुण्ड्रीम् वैकुण्ठवामाम् प्रकटाम् कदाम् सदाम् शरणम् प्रपद्ये रक्षोऽसुराणाम् कठिनोऽग्रगण्डा चेदच्चरचोडितदिग्गदायम् तम् नन्दकम् नाम हरे प्रदीप्तम् खड्गम् सदाहम् शरणम् प्रपद्ये विद्यानिनादश्रवणासुराणाम् चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याः शनिवादवर्षे शारङ्गम् सदाहम् शरणम् प्रपद्ये इमम् हरे पञ्चमहायुधानाम् स्तवम् पठेद्योनुदिनम् प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति वन्दे रमेश शत्रुजलाभिमुच्ये